यन्नवे भाजने लग्नः संस्कारो नान्यथा भवेत् कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। श्रोतृवृन्दान् अभिनन्दामि। इदानीं समापन्नः संस्कृत साप्ताहिकीति कार्यक्रमस्य प्रसारणकालः। तर्हि संस्कृत जगतः घटनाक्रमान् समाहृत्य भवतां सम्मुखं समुपस्थिता इयमहं लता कार्यक्रमस्य उद्घोषिका। मान्याः, यथा जानन्ति एव भवन्तः यत् कार्यक्रमस्य प्रारम्भः सुभाषितेन भवति। सुभाषितानि जीवनस्य आदर्शख्यापकानि भवन्ति। आयान्तु अद्यतनं सुमधुरं सुभाषितं श्रोतुं चलामः दिव्यानन्द झाः प्रति। यो ध्रुवाणि परित्यज्य ह्यध्रुवं परिसेवते ध्रुवाणि तस्य नश्यन्ति चाध्रुवं नष्टमेव तत्। जो निश्चित को छोड़कर अनिश्चित का सहारा लेता है उसका निश्चित भी नष्ट हो जाता है और अनिश्चित तो स्वयं नष्ट होता ही है। मित्राणि, इदानीम् अग्रे सरामः प्रसंग प्रभागं प्रति, यत्र मधुर ध्वनि लय ताल संवलितं प्रसंगं प्रस्तौति मम सहयोगी नरेन्द्र दत्त सीमवालः। नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तद्देवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। सम्मान्याः श्रोतारः, साप्ताहिक्यो वार्ताः इत्येषः अस्ति कार्यक्रमस्य अग्रिमः प्रभागः। अत्र प्रभागे आसप्ताहं प्रसार्यमाणाः देश-विदेशस्तरीयाः वार्ताः प्रस्तूयन्ते। संकलनकर्त्री प्रस्तोत्री चास्ति डॉक्टर सुषमा कुमारी। प्रधानमन्त्री नरेन्द्र मोदी हैदराबादे ISB संस्थाने स्नातक समारोहं सम्बोधितवान्। इंडियन स्कूल ऑफ बिजनेस संस्थानस्य युवच्छात्रान् व्यवसाय प्रबन्धन स्नातकात् च लघु व्यवसायान् प्रोत्साहयितुं समाधानानि च अन्वेष्टुम् आगृहीत्, येन आत्मनिर्भर भारतस्य लक्ष्यं प्राप्तं भवेत्। राष्ट्रपतिः रामनाथ कोविन्दः केरलस्य तिरुवनन्तपुरम क्षेत्रे महिला विधायकानां राष्ट्रिय सम्मेलनं सम्बोधितवान्। प्रोक्तवान् यत् भारतस्य स्वतन्त्रता संग्रामेण देशे लैंगिक समानतायाः आधारशिला स्थापिता। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्लीस्थे प्रगति मैदान क्षेत्रे ऐषमः देशस्य बृहत्तम भारत ड्रोन महोत्सवं 2022 इत्येतम् उद्घाटितवान्। ड्रोन विमानस्य सञ्चालकैः सह संवादं स्थापितवान्। सहैव आकाशे ड्रोन विमानानां प्रदर्शनम् अपि अवलोकितवान्। 2 दिवसात्मके भारत ड्रोन महोत्सवे 1600तोऽधिकाः प्रतिनिधयः भागं भजितवन्तः। प्रधानमन्त्री चेन्नई नगरे 6 महत्वपूर्णानाम् आधारगत परियोजनानाम् आधारशिलां स्थापितवान्। तेन 5 परियोजनाः च राष्ट्राय समर्पिताः। उक्तवान् यत् तमिल भाषा शाश्वत रूपास्ति, तमिल संस्कृतिः वैश्विकी, अथ तमिलनाडु वासिनः श्रेष्ठाः सन्ति।
सामयिक्यो वार्ताभ्यः पश्चात् अग्रिमः अनुभागः ज्ञानविज्ञानाख्यः साक्षात्कार प्रभागः अस्ति। अत्र साक्षात्कारे वयं संस्कृतक्षेत्रस्य विषयविशेषज्ञैः समं संवादं साधयामः। गुरुसंवादक्रमे अद्य अस्माकं समक्षम् उपस्थितो अस्ति काशी विद्वत् परम्परायाः संरक्षकः प्रसिद्धः वैयाकरणश्च डॉक्टर रामनारायण द्विवेदी वर्यः। भवता समं विशेष संवादाय समुपस्थितः अस्ति सुनीलः जोशी। वाराणसेयो विद्वत् परम्परायाः प्रबल प्रसारकः महर्षि बादरायण व्यास सम्मानेन अलंकृतः काशी विद्वत् परिषदः महामन्त्री काशी हिन्दू विश्वविद्यालये च व्याकरण विभागीयः आचार्यः श्री रामनारायण द्विवेदी वर्यः अस्ति अद्य अस्माकीनः विशेष संवादातिथिः। आचार्य प्रणम्यते, सुस्वागतं च भवताम् आकाशवाण्याम्। नमस्कारः। आचार्य, काश्याः विद्वत् परम्परायाः भवान् सुविज्ञः, अतः अस्माकं श्रोतारः जिज्ञासन्ते यत् वस्तुतः काश्याः विदुषां प्रभावः जगति कथं राराजते। अनादिकालादेव काशी विद्याया राजधानी आसीत्। तच्च काश्याः विदुषां कारणादेव वर्तते। काश्याः विद्वांसः सर्वत्र प्रामाणिकत्वेन बोध्यन्ते। कानां काशीयं जिज्ञासा सदा उदेति काश्यते प्रकाश्यते या सा काशी। काश धातु पदेन काशी शब्दस्य यदा व्याख्या क्रियते ज्ञान प्रकाशकत्वेन ज्ञानपुञ्जकत्वेन इयं काशी मोक्षदायिनी वर्तते। यथा विविध शास्त्रेषु अयोध्या मथुरा काशी काञ्ची अवन्तिका पुरी द्वारावती चैव सप्तैते मोक्षदायिका। इयं नगरी साक्षात् मोक्षदायिका। अन्य जानि नगराणि वर्तन्ते तत्र तु मोक्ष सहायिकाः एव। यथा स्कंद पुराणे वर्तते अन्यानि मुक्तिक्षेत्राणि काशी प्राप्तकराणि च काशीं प्राप्य विमुच्येद नान्यथा तीर्थकोटिभिः। साक्षात् मोक्षदायिनी काशी। अत्र ये जनाः निवसन्ति तेषाम् अवागमनः पुनर्न भवति। दाह संस्कारः सौभाग्यादेव अत्र लभते। पूर्वजन्म पुण्यात् अत्र भगवतः विश्वेश्वरस्य कृपा प्रसादात् एवत्र निवासः भवति। एवञ्च अधुनापि रात्रिं दिवं निस्वार्थं काशिकेयाः ये विद्वांसः भवन्ति शास्त्र रक्षणं कुर्वन्तो विद्वांसः अपि अत्र सन्ति। यतो नूनं काश्याः अत्रत्या विदुषां च महत्त्वं सर्वदा अधिकं विद्यते। आचार्य, भवता काश्याः महिमा सुवर्णितः सुख्यातश्च। आचार्य, बोधयतु कृपया काशी विद्वत् परिषद् कथं संस्कृत संस्कृति रक्षणे कार्यरता। अस्याः परिषदः च किम् अस्ति मूलोद्देश्यम्। इयं काशी विद्वत् परिषद् संस्कृतेः संस्कृतस्य च रक्षार्थं सर्वदा उद्यता सति। शास्त्रीयाणां धर्मशास्त्रीयाणां च समाधानाय सर्वदा जागरूका वर्तते। आक्षेप परिहार पूर्वकं समाधानाय सर्वदा जागरूका वर्तते। शास्त्रीयस्य वास्तविक तत्त्वस्य पारंपरिक शास्त्रार्थ विषये निर्णयः परिषदः अनया विधीयते। एवञ्च धर्मशास्त्रेषु देशेषु देशान्तरेषु च ये विषयाः आयान्ति तेषां सम्यक् रूपेण प्रतिपादन पूर्वकं समुचितं निर्णयं काशी विद्वत् परिषदा सदा दीयते। इयं परिषद् सर्वदा शास्त्र संरक्षणे पारंपरिक शास्त्राणां संवर्धनाय संरक्षणाय च प्रयत्नशीला वर्तते। समान हितकारिणी शास्त्रीय भावना च समाजे प्रदर्श्यते। काशिकेयाः ये विद्वांसः भवन्ति ते विविध शास्त्रेषु कृतभूरि परिश्रमाः। अतः अत्र ये विषयाः आयान्ति काशी विद्वत् परिषद पक्षे ये धर्मगुरवः भवन्ति धर्माचार्याः भवन्ति अन्येषु देशेषु इयं भावना वर्तते। काशी विद्वत् परिषदः यः निर्णयः दीयते सः निर्णयः समादरणीयः।
निर्णयः एवं च न्यायालयेषु उच्च न्यायालयेषु उच्चतम न्यायालयेषुपि इयं भावना वर्तते काशी विद्वत् परिषद पक्षतः ये निर्णयः आयान्ति तेव समादरणीयाः। आचार्य काश्याः काशी विद्वत् परिषदश्च महिमा पुनरपि भवता मनोज्ञरीत्या प्रतिपादितः। अतः अहम् अन्तिम प्रश्नरूपेण पृच्छामि यत् काशी हिन्दू विश्वविद्यालये कानि कानि शास्त्राणि पाठ्यन्ते। आधुनिक परिदृश्ये छात्राणां संस्कृत पठने विश्वविद्यालये उच्चशिक्षायां संस्कृत छात्राणां संख्यावर्धनाय च कानि कार्याणि क्रियन्ते। काशी हिन्दू विश्वविद्यालये पौरस्त्यं पाश्चात्यं च उभयमपि शास्त्रं विलसति। तत्तच्छास्त्रेषु परिनिष्ठिताः विद्वांसः गभीरं शास्त्रतत्त्वं बोधयन्ति। सम्प्रति सर्वैः सम्भूय संस्कृतछात्राणां कल्याणाय संस्कृतस्य च रक्षणाय प्राचीनाधुनिकयोः ज्ञानविज्ञानयोः सेतुरिव नूतनः प्रकल्पः अत्र विश्वविद्यालये समुपलभ्यते। अस्माकं काशी हिन्दू विश्वविद्यालये नैकशास्त्रेषु यथा वेदांगशास्त्रेषु धर्मशास्त्रेषु साहित्यशास्त्रेषु ज्योतिषशास्त्रेषु एवं च धर्मागम जैन बौद्ध दर्शन इत्यादि शास्त्रेषु पारंपरिक संरक्षणाय महामना संस्कृत विद्या धर्म विज्ञान संकाय नामाख्येन अयं संकायः संस्थापितः। एवं च पृथक रूपेण काशी हिन्दू विश्वविद्यालये कला संकायेऽपि संस्कृत विभागः स्थापितः। तत्र आधुनिक विषयेषु ये विषयाः भवन्ति तत्र पाठ्यक्रमः भवन्ति। एवं च अस्मिन्नेव विश्वविद्यालये आयुर्वेद चिकित्सालयः एवं च शल्य चिकित्सालयः आधुनिक शल्य चिकित्सा विविध रूपेण प्रवर्तिता वर्तते। आचार्य द्विवेदीवर्य भवता प्रोदीरिता वाराणसेय संस्कृत संरक्षण परंपरा ध्रुवम् आकर्षयति दैशिक वैदेशिक श्रोतॄन् भारतीय ज्ञान परंपरायाः प्रसारार्थम् अहम् आकाशवाणी पक्षतः भवते करोमि धन्यवाद ज्ञापनम्। अस्माभिः सह संवादार्थं विशेष वार्ता विज्ञापनार्थं धन्यवादः पुनश्च नमो नमः। नमस्कारः। नमो नमः। माननीयाः श्रोतारः, अधिविश्वं संस्कृतक्षेत्रे विधीयमानाः विशिष्ट गतिविधिख्यापकाः प्रबन्धाश्चापि अत्र प्रस्तूयन्ते। तर्हि संस्कृत दिग्दर्शन क्रमाख्ये अस्मिन् चरणे मम सहयोगिनी डॉ सुषमा कुमारी प्रस्तौति संस्कृत जगतः वार्ता विशिष्टान्। वैश्विक संस्कृत मंचेन सद्य एव दिल्ली विश्वविद्यालये आयोजितं प्रथम वैश्विक संस्कृत सम्मेलनं, यस्मिन् विद्वज्जनैः शोधच्छात्रैः च 2 दिवसं यावत् वाल्मीकि रामायणे संस्कृति वैज्ञानिकी च संचेतना शोध प्रस्तुति माध्यमेन चर्चिता। महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य योग विभाग पक्षतः अन्ताराष्ट्रिय योग दिवसमालक्ष्य मासात्मकं योग महोत्सवं हनुमान वाटिकायां शुभारम्भितम्। छत्तीसगढ़े बिलासपुरे कौशल संस्कृत समित्या सम्बद्ध पाणिनीय शोध संस्थानेन एकस्याः लुंग लकार स्पर्धायाः कृते परीक्षायाः आयोजनम् आयोजयिष्यति। खरखुरा गया बिहारस्थेन ब्रजभूषण संस्कृत महाविद्यालयेन अमृत महोत्सव कार्यक्रमान्तर्गतम् एकस्याः साप्ताहिक व्याख्यानमालायाः आयोजनम् अन्ताराष्ट्रिय संस्कृत मंच द्वारा आयोजितः। विषयो अवर्तत भारतीय ऋषीणां पर्यावरण चिन्तनम्। नवदिल्लीस्थेन केन्द्रीय संस्कृत विश्वविद्यालयेन CUET अन्तर्गतं साक्षात् प्रणालिकया आचार्य शिक्षाशास्त्री शिक्षाचार्य पाठ्यक्रमाणां च कृते आवेदनानि आमन्त्रितानि। झारखण्डे देवगढ़े लक्ष्मी देवी श्रोफ आदर्श संस्कृत महाविद्यालये विभिन्न रिक्त पदानां कृते आवेदनानि आमन्त्रितानि। मित्राणि, अद्यतने बालमनोवल्लरी प्रभागे मम सहयोगिनी डॉ साधना शर्मा शिक्षा संवलिताम् एकां कथां श्रावयिष्यति। तावत् ध्यानेन श्रूयन्ताम्। बालः, अद्य अहं पञ्चतन्त्रस्य एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति काकः एवं लोमशः। कस्मिंश्चित् वने एकः लोमशः आसीत्। सः अतीव
बुभुक्षितः आसीत्। अकस्मात् सः एकं काकं पश्यति। काकस्य मुखे रोटिका आसीत्। सः काकः वृक्षस्य शाखायाम् उपविशन् आसीत्। लोमशः काकात् रोटिकां ग्रहीतुम् उपायं चिन्तयति। सः काकम् अकथयत्, काकभ्रातः, काकभ्रातः, त्वम् अत्यन्तः सुन्दरः असि। तव स्वरः अपि मधुरः भवेत्। अहं तव गीतं श्रोतुम् इच्छामि। काकः स्वप्रशंसां श्रुत्वा प्रसन्नः अभवत्। सः यदा गायति तदा तस्य मुखात् रोटिका अधः पतति। लोमशः तां रोटिकां गृहीत्वा शीघ्रं ततः पलायनं करोति। अत एव बालाः मिथ्यां प्रशंसां श्रुत्वा कदापि न आचरणीयम्। श्रोतृवृन्दाः, इदानीम् ऐक्यभावद्योतकम् एकं भारतं श्रेष्ठं भारतम् इति प्रभागविशिष्टं कर्णगोचरीकर्तुम् अग्रे सरामः, यत्र तिसृषु भाषासु पञ्चवाक्यानि शिक्षयति मुदिता वेतालः। प्रथमं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथम ग्रंथः कः अस्ति। पहला वाक्य है, संस्कृत व्याकरण का प्रथम ग्रंथ किसे माना गया है। मैथिली में संस्कृत व्याकरण केर पहिल ग्रंथ ककरा मानल गेल अछि। द्वितीयं वाक्यमस्ति, संस्कृत व्याकरणस्य प्रथमः ग्रंथः अष्टाध्यायी अस्ति। दूसरा वाक्य है, अष्टाध्यायी संस्कृत व्याकरण का प्रथम ग्रंथ है। मैथिली में अष्टाध्यायी संस्कृत व्याकरण केर पहिल ग्रंथ अछि। तृतीयं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां कः कृतवान्। तीसरा वाक्य है, अष्टाध्यायी की रचना किसने की। मैथिली में अष्टाध्यायी का रचना के कैलनी। चतुर्थं वाक्यमस्ति, अष्टाध्यायी ग्रंथस्य रचनां महर्षिः पाणिनिः कृतवान्। चौथा वाक्य है, अष्टाध्यायी की रचना पाणिनि ने की है। मैथिली में अष्टाध्यायी का रचना आचार्य पाणिनि कैलनी। पंचमं वाक्यमस्ति, महर्षि पतंजलि कृतं महाभाष्यं संस्कृत व्याकरणस्य द्वितीयं ग्रंथमस्ति। पांचवा वाक्य है, दूसरा संस्कृत व्याकरण का ग्रंथ पतंजलि कृत महाभाष्य है। मैथिली में संस्कृत व्याकरण केर दोसर ग्रंथ पतंजलि कृत महाभाष्य थिक। धन्यवादाः। संस्कृत समुपासकाः श्रोतृवृन्दाः, साम्प्रतं प्रस्तूयते आन्वीक्षिकी प्रभागः। अत्र क्रमे प्रवर्तमान सप्ताहे घटिताः अविस्मरणीयाः इतिहासगताः वृत्तान्ताः सविशेषं स्मर्यन्ते। तावत् श्रूयन्ताम्। गतशताब्द्याः दिसम्बरमासस्य 24 दिनाङ्के संस्कृतजगतः मूर्धन्यः विद्वान् महामहोपाध्यायः रमाकान्तशुक्लवर्यः जन्म लब्धवान्। सः पद्मश्री राष्ट्रपति सम्मान प्रमाणपत्रादिभिः अनेकैः सम्मानैः सम्मानितः आसीत्। मे मासस्य 18 दिनाङ्के अन्ताराष्ट्रिय संग्रहालय दिवसः आमान्यते। गतशताब्द्याः 98तमे वर्षे मे मासस्य 25 दिनाङ्के भारतीय चलच्चित्र जगतः प्रसिद्धः संगीतकारः लक्ष्मीकान्तः निधनम् उपगतः। तेन प्यारेलाल वर्येण समं सम्मिल्य नैकानि पद्यानि लयबद्धानि कृतानि आसन्। सहृदयाः श्रोतारः, साम्प्रतं सम्प्राप्ता एतस्य अङ्कस्य समापनवेला। ततः प्राक् परं कार्यक्रमविषये भवतां प्रतिक्रियापरं निवेदनम्। एतं साप्ताहिक कार्यक्रमं श्रुत्वा भवन्तः सततं नैकान् सन्देशान् सम्प्रेषयन्ति। सन्देशमाध्यमेनैव वयम् अत्र भवद्भिः सह भवामः सम्प्रेरिताः। तर्हि संस्कृत साप्ताहिकी विषयिणीः स्वीय भावनाः सम्प्रेषयितुम् अस्माकम् ईमेल सङ्केतं सन्धारयन्तु। अस्माकम् ईमेल सङ्केतोऽस्ति sanskritasaptahiki@gmail.com। अनेनैव सह अधुना अत्रैव अवसानं संघोषयामः। अभिनवाङ्कैः सह पुनरागमिष्यामः। तावत् शुभं भूयात्।
मङ्गलं भूयात्।